यावती वेदिः तस्या एतावतदेव भ्रातृव्यम् निर्भज्य आत्मन उत्तरम् परिग्राहम् परिगृह्णाति ऋतमश्रितसदनमश्रितश्रीरसीत्याह यथा ऋजुरेवैतत् क्रूरमिव वा एतत् करोति यद्वेदिम् करोति धा असि स्वधा असीति योजुप्यते शान्ती उर्वी चासि वस्वी चासीत्याह उर्वीमेवैनाम् वस्वीम् करोति पुरा क्रूरस्य विसृपो विलप्स्यन्नित्याह मेध्यत्राय उदादाय पृथिवीम् दीरदानुर्यामैरयम् चन्द्रमसि स्वधाभिरित्याह यदेवास्य अमेध्यम् तदपहत्य मेध्याम् देवरजनीम् कृत्वा यदश्चन्द्रमसि मेध्यम् तदस्यामे रजति ताम् धीरासो अनुदृश्य रजन्तनित्याहानुख्यार्ति प्रोक्षणीरासादज यद्वा परिरुपसादज सुवंशस्तुतश्च समृद्धि पत्नीकुम् सन्नह्य आज्येनो देहीत्याहानुपूर्वताजी प्रोक्षणीरासादजति आपो वै रक्षोऽग्निः रक्षसामपहत्यै यस्य वत्त्वम् सादजति उवाच हासितो दैवलः एतावतीर्वा अमुष्मिल्लोक आप आसन् यावतीः प्रोक्षणीरिति तस्मात् बह्वीरासाद्याः स्फमुदस्यन् यन्विश्यात्कण्ठानेत् शुचैवैनमर्पयति वज्रो वै स्फः यदन्वञ्चन्धारयेत् वज्रेद्वर्युः क्षण्वीत पुरस्तात्तिर्यञ्चन्धारयति वज्रो वै स्फः वज्रेणैव यज्ञस्य दक्षिणतो रक्षागस्य वहन्ति अग्निभ्याम् प्राजश्च प्रतीचश्च स्फेनोदीचश्चाधराजश्च स्फेन वा एष वज्रेणास्यैपात्मानम् भ्रातृव्यमपहत्य उत्तरेऽधि प्रवृष्टति यथोपधाय वृष्टन्त्येवम् हस्तावपने निक्ते आत्मानमेव पवजते स्थिम् प्रक्षालयति मेध्यत्वाय अथोपाप्पनदेव भ्रातृव्यस्यन्यङ्गम् चिनत्ति यद्वा बर्हिरुपसादयति युक्तिः यज्ञस्य मिथुनत्वाय अथो पुरोरुचमेवैताम् ददाति उत्तरस्य कर्मणोऽनुख्यात्यै न पुरस्तात् प्रत्यगुपसादयेत् यत्पुरस्तात् प्रत्यगुपसादयेत् अन्यत्राहुतिपथादिध्वम् प्रतिपादयेत् प्रजा वै बर्हिः अपराद्भिजात् बर्हिषा प्रजानाम् प्रजननम् पश्चात् प्रागुपसादयति आहुतिपथे नेध्वम् प्रतिपादयति सम्प्रत्येव बर्हिषा प्रजानाम् प्रजननमुपैति दक्षिणमिध्वम् उत्तरम् बर्हिः आत्मा वा विद्वः प्रजा बर्हिः प्रजाह्यात्मन उत्तरदनातीर्थे ततो मेधमुपनीय यथा देवतमेवैनः प्रतिष्ठापयति प्रतिष्ठति प्रजया पशुभिर्यजमानः हरिः ओम् निर्धूतकृतान्तः कोऽन्यस्त्वत्तो लोकगुरो शम्भो शिव शिव शङ्कर शिव शिव पतितावन श्री परमशिव शम्भो शिव शिव सर्वात्मक शिव संसारान्मां त्राहि शिव शम्भो शिव शिव शम्भो शिव शिव शम्भो शिव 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 शम्भो शम्भो पुरहर शम्भो स्मर हर शम्भो हर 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 शम्भो चिन्तलपाटीत्युपनामायं चिन्ताशतहतचित्तैः कुटुम्बरामः कृतवान् विनुतिं कृपया पाहि महेश शिव जन्मान्यपि कति कर्माण्यपि कति नातीता मम पितरः कति मातृसहोदरपुत्रा वा कति वा कान्ताः कथय शिव माया संसृतिचक्रेणादौ भ्रामं भ्रामं शिव विवशः भिन्नः शीर्णः खिन्नस्तुन्नो
भीतस्त्वत्पदमूलमुपेतः अभयं दिश मे सभयस्य विभो भवेतुभ्यं प्रमथपते शुभदाय सतां शिवकनकसभाविभवे कुर्वे विनतिमहं न भयं कस्यचिदस्तु जगत्यां मत्तोऽन्यस्य महेश शिवा न मम स्याद्भयमन्यस्मादपि न मयेतत्ते मितकृत्वः पूर्णं ब्रह्म सनातनमेकं माया तद्गुणकार्यविमुक्तं शुद्धं बुद्धं शिवमभयं हृदि बुद्ध्वा शम्भो पूर्णस्यां शुद्धं बुद्धं शिवमभयं हृदि बुद्ध्वा शम्भो पूर्णस्यां शुद्धं बुद्धं शिवमभयं हृदि बुद्ध्वा शम्भो पूर्णस्याम् वेणीं सितेतरसमीरणभोजितुल्यां वाणीं च केकिकुलगर्वहरां वहन्तीं वेणीं सितेतरसमीरणभोजितुल्यां वाणीं च केकिकुलगर्वहरां वहन्तीं श्रोणीं गिरिस्मय विभेदचणां दधानां वाणीमनन्यशरणं प्रपद्ये श्रोणीं गिरिस्मय विभेदचणां दधानां वाणीमनन्यशरणं प्रपद्ये वाचः प्रयत्नमनपेक्ष्य मुखारविन्दात् वाताहताब्धिलहरी मदहारदक्षाः वाचः प्रयत्नमनपेक्ष्य मुखारविन्दात् वाताहताब्धिलहरी मदहारदक्षाः वादेषु यत्करुणया प्रगलन्ति तां त्वां वाणीमनन्यशरणं प्रपद्ये वादेषु यत्करुणया प्रगलन्ति तां त्वां वाणीमनन्यशरणं प्रपद्ये राकाशशाङ्कसदृशाननपङ्कजातां शोकापहारचतुराङ्घ्रिसरोजपूजां राकाशशाङ्कसदृशाननपङ्कजातां शोकापहारचतुराङ्घ्रिसरोजपूजां पाकारिमुख्यदिविशत् प्रवरेड्यमानां वाणीमनन्यशरणं प्रपद्ये पाकारिमुख्यदिविशत् प्रवरेड्यमानां वाणीमनन्यशरणं प्रपद्ये बालोडुपप्रविलसत्कचमध्यभागां नीलोत्पलप्रतिभटाक्षि विराजमानां बालोडुपप्रविलसत्कचमध्यभागां नीलोत्पलप्रतिभटाक्षि विराजमानां कालोन्मिषत् किसलयारुणपादपद्मां वाणीम् अनन्यशरणं
शरणं प्रपद्ये कालोन्मिषत् किसलयारुण पादपद्मां वाणीमनन्य शरणं प्रपद्ये वाणीमनन्य शरणं प्रपद्ये वाणीमनन्य शरणं प्रपद्ये